जय जय गुरुकुलम् एकदन्तनामं विद्याभ्यास समेता बाला भजनं गायतु संगतं। जय जय गुरुकुलम् एकदन्तनामं गीताध्ययनरता वयं धर्ममार्गे प्रस्थिता ज्ञानदीपं वहामः आचार्यानुग्रहेण च। We are staying in Sri Ramnagar Basti, Banjara Hills. For the last 3 years, every Saturday, we have learnt Bhagavad Gita, Sanskrit, Hanuman Chalisa, bhajans, etc. with the help of Dayanand Sir and Acharya Sadguna Garu. Gurur Brahma, Gurur Vishnu, Gurudevo Maheshwaraha, Guru Sakshat Parabrahma, Tasmai Shri Gurave Namaha. Om Shri Paramatmane Namaha. अथ द्वादशोऽध्यायः भक्ति योगः। अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुरेव परब्रह्मा तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्ना विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तो व्योमातीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्म सम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धुश्च ज्ञापनं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। मम नाम पूजिता, अहं बालिका, अहं सप्तमकक्षायां पठामि। अहं श्रीरामनगरे वसामि। अहं वैद्या भवितुम् इच्छामि। मम मातुः नाम राजमणि, मम पितुः नाम रामचन्द्रः, मम गुरुः नाम आचार्य सद्गुण। इदानीम् अहम् एकश्लोकी रामायणं वदामि। पूर्वं रामतपोवनादिगमनं
हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावण कुम्भकर्णहननम् एतद्धि रामायणं। धन्यवादः। इदानीम् अहम् एकं सुभाषितं वदामि। न चोरहार्यं न च राजहार्यं न भ्रातृभाज्यं न च पारकारि व्यये कृते वर्तत एव नित्यं विद्याधनं सर्वधनप्रधानं धन्यवादः। इदानीम् आवां रामशब्दः वदामि। अकारान्तः पुल्लिङ्गो रामशब्दः। रामः रामौ रामाः रामं रामौ रामान् रामेण रामाभ्यं रामैः रामाय रामाभ्यं रामेभ्यः रामात् रामाभ्यं रामेभ्यः रामस्य रामयोः रामाणां रामे रामयोः रामेषु हे राम हे रामौ हे रामः हे राम रामाः। गलूरु मुकुन्दः मुकुन्दस्य मेत्रं काशीं गच्छति। मङ्गलूरु मुकुन्दः मुकुन्दस्य मेत्रं मेत्रस्य पत्नी काशीं गच्छति। मङ्गलूरु मुकुन्दः मुकुन्दस्य मेत्रं मेत्रस्य पत्नी पत्न्यः पुत्रः काशीं गच्छति। मङ्गलूरु मुकुन्दः मुकुन्दस्य मेत्रं मेत्रस्य पत्नी पत्न्यः पुत्रः पुत्रस्य शुनकः काशीं गच्छति। मङ्गलूरु मुकुन्दः मुकुन्दस्य मेत्रं मेत्रस्य पत्नी पत्न्यः पुत्रः पुत्रस्य शुनकः शुनकस्य पुच्छं काशीं गच्छति। मङ्गलूरु मुकुन्दः मुकुन्दस्य मेत्रं मेत्रस्य पत्नी पत्न्यः पुत्रः पुत्रस्य शुनकः शुनकस्य पुच्छं पुच्छस्य दुर्गन्धं काशीं गच्छति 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 काशीं गच्छति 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 काशीं गच्छति। धन्यवादः। मम माता देवता मम माता देवता अति सरला मयि मृदुला अति सरला मयि मृदुला गृहकुशला साहतुला गृहकुशला साहतुला मम माता देवता मम माता देवता पाययति दुग्धं भोजयति पक्तं पाययति दुग्धं भोजयति पक्तं लालयति नित्यं तोषयति चित्तं लालयति नित्यं तोषयति चित्तं मम माता देवता मम माता देवता सायंकाले नीराजयति सायंकाले नीराजयति पठयति च मा शुभं करोति पठयति च मा शुभं करोति मम माता देवता मम माता देवता रात्रौ अङ्के मां स्वावयति
रात्रौ अङ्के मां स्वावयति मधु मधु मधुरं गीतं गायति मधु मधु मधुरं गीतं गायति मम माता देवता मम माता देवता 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 धन्यवादः Very clear pronunciation. Only thing is you have to learn to chant in a little high tone. When you chant without mic, I should be able to hear very clearly. That means you should be very high tone. Therefore, I wish you all the best, and then all of you, those who wanted to become doctors, all of you become doctors, and the Sikshika, let her become a teacher. My best wishes to all of you to be whatever you want to be. Om. स्वामी साक्षात्कृतानन्द सरस्वती समक्षं वयं स्थिता करोति अनुग्रहं तस्य चरणेन तमस्तकाः जय जय गुरुकुलम् एकदन्तनामं जय जय गुरुकुलम् एकदन्तनामं विद्यां ददातु न स्वामी धर्मं दृढं करोतु न संसारे दीपशिखेव प्रकाशं दद्महे वयं भक्तिगाननिनादेन पावयाम गुरुकुलम् एकदन्तस्य छायायां वर्धाम बालकाः सदा जय जय गुरुकुलम् एकदन्तनामं जय जय गुरुकुलम् एकदन्तनामं जय जय गुरुकुलम् एकदन्तनामं जय जय गुरुकुलम् एकदन्तनामं हनुमान चालीसा संस्कृतस्वरे उच्चै घोषयाम भक्त्यार्दे निष्ठिताम जय जय गुरुकुलम् एकदन्तनामं जय जय गुरुकुलम् एकदन्तनामं जय जय गुरुकुलम्